सत्यमशीमहे पशूनागुं रूपमन्नस्य मये श्रीश्रयतां यशः कर्धमेन प्रजा भूता मयि सम्भव कर्धमा श्रियं भाषय मे कुले मातरं पद्ममालिनी आपश्रजन्तु स्निग्धाने चित्ते तव समे गृहे निज देवीं मातरं श्रियं भाषय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महामः आर्द्रां यः करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महामः तां महामः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभोतं गावो दास्योश्वा विन्देयं पुरुषानहम् यश्रुतिः प्रयतो भूत्वा जुहुयादाज्ञमन्वहम् श्रियः पञ्चदशश्चञ्च श्रीकामः सततं जवेत् आनन्दः कर्तमश्चैव चित्रेत इति विश्रुताः ऋषयस्ते त्रयः पुत्रा स्वयं श्रीदेविदेवता पद्मासने पद्मभूरो पद्माक्षे पद्मसम्भवे ब्रह्मान् फलस्व पद्माक्षे येन सौख्यं लभाम्यहम् अश्वराय जगोराय धनधाय महाधने धनं मे जुषतां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्तेश्वाय विगोरथम् प्रजानां भवसि माता आयुष्मन्तं करोतु माम्